श्रीमन्महागणाधिपतये नमः। श्रीवेदपुरुषाय नमः। गणनाथ सरस्वतीं रविशुक्रबृहस्पतिं पञ्चैतां संस्मरे नित्यं वेदवाणीं प्रवर्तयेत्। हरिः ओं। स्वस्ति न इन्द्रो वृद्धसर्वाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु बृहदस्वा मरुतः पृष्णीमातरः शुभञ्जावानो विदधे को जगमया अग्निर्जिह्वा मानवः सूरचक्षुषो विश्वे नो देवा अवसागमन्यः भद्रां कर्णेभिः शृणुयाम देवा भद्रां पश्येमाक्षभिर्जजत्राः स्थिरैरङ्गैस्तुष्टुवाग्गुंसनो विप्रसेमहि देवहितं जदायुः शतमिन्नु शरदो अन्ति देवा जत्रा नश्चकरा जरशन्तनो नाम पुत्रासो जरपितरो भवन्ति मानो मध्यारीरिखतायुर्गन्तो अदितिर्द्यौरदितिरन्तरिक्षमदितिर्माता स पिता स पुत्रः विश्वे देवा अदितिः पंचजना अदितिर्जातमदितिर्जनितवम् द्यौः शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तिरोखदयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्ति ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि यतो जतः समीहसे ततो नो अभयं कुरु सन्नः कुरु प्रजाभ्यो भयन्नः पशुभ्यः सुशान्तिर्भवतु सर्वारिष्ट शान्तिर्भवतु शान्तिः शान्तिः शान्तिः। नमः पार्वतीपतये हर हर महादेव शंभो।